निर्गुणनिष्कलनित्यनिरञ्जननिर्गतमत्सरगम्यदयालो संसारेऽस्मिन् निर्गतसारे पाहि विपारे दशवदनारे। कोऽयं पुत्रः केयं जाया मायासेयं मर्दय रागम् सर्वसमत्वं सर्वहितत्वं सत्सङ्गित्वं देहि विभो मे। विश्वारम्भं विष्णोर्नामम् अस्तु सहस्रं सकलस्तुत्यं नाम तु रामेत्यमलमिदन्ते तारकमृषयः परिभाषन्ते। सीताकामिन्निह भीतानां चरणं शरणं तव यातानां जननक्लेशं मरणक्लेशं नाशय गमनागमनक्लेशम्। चतुरास्यत्वं चक्रधरस्त्वं प्रमथेशस्त्वं परमात्मा त्वं सनकप्रभृतिस्तुतगुणमेतद्व्यूहचतुष्कं बहुकीर्तेते। नास्ति वपुस्ते नास्ति तवाख्या नास्ति च कर्म स्वस्तिद विष्णो मायाकल्पितमिदमखिलं ते रूपं कर्म च नाम च विविधम्। तत्त्वसमूहादुपरिलसन्तं पुरुषं साङ्ख्याः प्रवदन्ति त्वाम् दशशतपत्रे दशमुखशत्रो योगविदस्त्वामालोकन्ते। जैमिनिमुख्याः कर्मश्रौतं देवपते ते वैभवमाहुः वेदान्ते ये निष्ठितमतयस्ते प्राहुस्त्वामेकमभेदम्। तव च ममापि च भेदाभावं दूरदृशां परकथयति वाणी मम तु तया भूद्दशमज्ञानं दशवदनारे दशमस्यैव। इति श्रीरामगीता समाप्ता। हरिः ओम्।